भारतं पूर्वम् इदानीं च पुरी जगन्नाथस्य आवासभूमिः। पुरीनगरं भारतस्य पूर्वसमुद्रतटे ओरिस्साराज्ये अस्ति। अतिप्राचीनं नगरम् एतत्। अत्रत्याः इष्टदेवाः जगन्नाथः, तस्य अग्रजः बलरामः, तदनुजा सुभद्रा च। इदानीं यत् जगन्नाथमन्दिरम् अस्ति तत् चोळागङ्गदेवेन 12शे शतके निर्मापितम्। ततः पूर्वम् एषः मूर्तिः अन्यस्मिन् मन्दिरे, अन्येषु मन्दिरेषु वा आसीत्। अत्रत्यः जगन्नाथः काष्ठमयः। काष्ठमयत्वस्य विषये एवं हि श्रूयते यत् एतस्यां प्रतिमायां रहस्यमयः कश्चन पदार्थः अस्ति। नूतना प्रतिमा यदा प्रतिष्ठाप्यते तदा सः पदार्थः तस्यां निधीयते इति। स च पदार्थः कृष्णस्य भौतिकशरीरस्य अवशेषः। तं च विश्वावसुनामकः आदिवासिनायकः पेटिकायां संस्थाप्य पूजयति स्म। विश्वावसुः तस्य शबरस्य वंशे जातः, यश्च श्रीकृष्णे बाणप्रयोगं कृतवान् आसीत्। पूर्वम् इन्द्रद्युम्नः नाम राजा आसीत्। तस्य मनसि कदाचित् विचारः आगतः यत् श्रीकृष्णस्य शरीरस्य अवशेषः पुरीनगर्याः समीपे स्थिते अरण्ये कुत्रचित् स्यात् एव इति। अतः सः चतसृषु दिक्षु चतुरः तीक्ष्णमतीन् प्रेषितवान् अवशेषस्य अन्वेषणार्थम्। तेषु अन्यतमः विद्यापतिः पूर्वदिशायां गत्वा विश्वावसोः अतिथिः जातः। विश्वावसोः पुत्री ललिता। विद्यापति ललितयोः मध्ये अनुरागः उत्पन्नः। अल्पे एव काले तौ विवाहितौ जातौ। कदाचित् विद्यापतिः ज्ञातवान् यत् श्वशुरः प्रतिदिनं काञ्चित् गुहां गत्वा कमपि पदार्थं पूजयति इति। सः श्वशुरम् उक्तवान्, अहं भवता पूज्यमानं वस्तु द्रष्टुम् इच्छामि इति। विश्वावसुः तस्य नेत्रे वस्त्रेण बद्ध्वा तं गुहां नीतवान्। किन्तु विद्यापतिः मार्गाभिज्ञानाय किञ्चित् उपायं कृतवान्। सः गमनसमये सर्षपान् नीत्वा मार्गे पातितवान्। तत्र गमनान्तरं विद्यापतिः सुस्पष्टं ज्ञातवान् यत् गुहायां श्रीकृष्णस्य अवशेषाः सन्ति इति। ततः प्रतिगमनानन्तरम् अल्पे एव काले तेन पातिताः सर्षपाः अङ्कुरिताः। एतेन विद्यापतिः मार्गं ज्ञातवान्। कदाचित् सः एकः एव अरण्यं गतवान्। ताम् एव सर्षपपङ्क्तिम् अनुसरन् सः गुहां प्राप्तवान्। तत्रत्याम् अवशेषयुक्तां पेटिकां नीतवान्। राज्ञे इन्द्रद्युम्ना दत्तवान् च। इन्द्रद्युम्नः अतीव सन्तुष्टः अभवत्। सः अरण्यं गत्वा विश्वावसुम् उक्तवान्, भगवतः अवशेषान् सर्वेभ्यः दर्शयितुम् एषः सुकालः इति। विद्यापति ललितयोः वंशे जाताः एव जगन्नाथस्वामिनः पूजां कुर्वन्ति। विद्यापतिः ब्राह्मणः, ललिता व्याधवंशीया। एतस्मात् ज्ञायते यत् तत्काले जातिभेदः महत्वोपेतः न आसीत् इति। स्वामिनः जगन्नाथस्य यात्रा जुलै मासे प्रवर्तते। कृष्णस्य मथुरायात्रां स्मारयति एषः रथोत्सवः। लक्षशः जनाः एतस्मिन् रथोत्सवे भागं वहन्ति। मन्दिरे प्रसादरूपेण यादृशं दीयते तादृशम् एव सहस्राधिकवर्षेभ्यः पूर्वं जनाः सेवन्ते स्म। पुर्याम् अन्यानि अपि अनेकानि मन्दिराणि सन्ति। आधुनिकसौलभ्यानि अत्र सन्ति। अत्रत्यं समुद्रतीरम् अतिरमणीयम् अस्ति। अतः आकर्षकं विहारस्थलं तत्। प्रतिदिनं सहस्रशः तीर्थयात्रिणः पर्यटकाः च समुद्रस्नानं कृत्वा सिकतामये तीरे विहारं कुर्वन्ति। पुरीनगरं संस्कृताध्ययनस्य अपि केन्द्रम् अस्ति।
आयुर्वेदाध्ययनसंस्थाः अपि तत्र सन्ति।